दशकं 25। नारायणाः किल गुरु भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। श्रीहरये नमः। स्तम्भे घट्टयतो हिरण्यकशिपो कर्णौ समाचूर्णयन् आकूर्णज्जगदण्डकुण्ठगुहरो घोरस्तवाभूत्रवः। श्रुत्वायं किल दैत्यराजहृदये पूर्वं गदाप्यश्रुतं कम्भः सम्पपादचलितो यं भोजभूर्विष्टरात्। दैत्ये दिक्षु विसृष्टचक्षुषि महा सम्भ्रम्भिणी स्तम्भत सम्भूतं न मृगात्मकं न मनुजा कारं वपुस्थे विभो। किं किं भीषणमेतदद्भुतमिति व्यभ्रान्तचित्ते सुरे विस्फूर्दद्वलोग्ररोम विकसत् वर्ष्मा समाजृम्भताः। तप्तस्वर्णसवर्णघूर्णदधिरुक्षाक्षं सटाकेसर प्रोत्कम्पप्रणिकुम्भितां परमहो जीयातभेदं वपुः। व्याता व्याप्तमहाधरी सकमुखं खड्गोग्रवल्गन्महा जिह्वा निर्गमदृश्यमानसुमहा दंष्ट्राय घोढामरम्। उत्सर्भद्वलिभङ्गभीषणहनुं रस्वस्तवीयस्तर ग्रीवं पीवरदोषतोद्गतनख घ्रूरां सुधूल्रोल्पणं व्योमोल्लङ्घिगनाघनेपमघना भ्रत्वान निर्धावित स्पर्धालुप्रकरं नमामि भवतस्तन्नारसिंहं वपुः। नूनं विष्णुरयं निहन्य मुमुति भ्राम्यद्गदाभीषणं दैत्येन्द्रं समुभाद्रवन्तमधृता दोर्भ्यां पृथुभ्याममुं वीरो निर्गलितोऽथ खड्गफलके गृह्णन् विचित्रश्मन् रमान् व्यावृण्वन् पुनरापपादभुवन ग्रासोद्यतं त्वामहो। भ्राम्यन्तं दिदिचाधमुं पुनरपि प्रोद्गृह्य दोर्भ्यां जवान् द्वारे तोरुयुगे निपात्य नकरान् व्यत्काय वक्षो भुवि निर्भिन्दन्नदिगर्भनिर्भरकल द्रक्ताम्बुबद्धोत्सवं पायं पायमुदैरयो बहुजगत् संहारि सिंहारवान्। त्यक्त्वा तं हतमाशु रक्तलहरी सिक्तो न मद्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपटलीं चाखाद्यमानो त्वयि भ्राम्यद्भूमिविकम्पिताम्बुदिकुलं व्यालोलशैलोत्करं प्रोत्सर्पत्कचरं चराचरमहो दुस्तामवस्थां दधौ। तावन्मां सवपाकरालवपुषं घोरान् क्रमालाधरं त्वां मध्ये सबमेदरोषमुषितं दुर्वारगुर्वारवम् अप्येतुं न शाखः कोऽपि भुवने दूरोऽस्ति ताभिरव सर्वे शर्वविरिञ्च वासवमुख प्रत्येकमस्तोषथ भूयोऽप्यक्षतरोषधाम्नि भवति ब्रह्माज्ञया बालके प्रह्लादे पदयो नमत्यपभये कारुण्यभाराकुलः शान्तस्त्वं करमस्य मूर्ध्नि समधात् स्तोत्रैरद्। तोद्गायथ तस्याघामतियोऽपि ते नितवरं लोकाय चानुग्रहम्। एवं नाटितरौद्रचेष्टितविभो श्रीतापनीयाभिध श्रुत्यन्तस्फुटगीत सर्वमहिमन् नत्यन्तशुद्धाकृते तत्थादृङ्गिणि किलोत्तरं पुनरहो कस्त्वां परोल्लङ्घयेत्। प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि मां। प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि मां। प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि मां। प्रह्लाद महाराज की जय। नरसिंहमूर्ति की जय। सर्वत्र गोविंद नाम संकीर्तनं। गोविंद गोविंद।